अथ अष्टाध्यायी रुद्रे द्वितीयोऽध्यायः। हरिः ॐ। सहस्रशिरखा पुरुखा सहस्राक्ष सहस्रपात् स भूमिगुं सर्वतो स्मृत्वा ततिष्ठदशाङ्गुलम्। पुरुख एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वसैशानो यदन्नेनातिरोहति। एतावान्यस महिमातो जयायांश पुरुखः पादो स विश्वा भूतानि त्रिपादस्यामृतं दिवि। त्रिपादूर्ध्व उदेत पुरुखः पादो सेहा भवत् पुनः ततो विश्वं व्यक्रामत्शासनानशने अभि। ततो विराड जायतो विराजो अधिपुरुखः स जातो अत्यरिचत पश्चात् भूमिमथो पुरः। तस्मायज्ञः सर्वहुतः सम्भृतं बृहदाज्यं पशुंस्तां चक्रे वायव्यानारण्यान् ग्राम्याशये। तस्मायज्ञः सर्वहुतः रुचः सामानि जग्निरे छन्दांगुंसि जग्निरे तस्मायजुस्तस्मात् अजायत। तस्मात् अश्वा अजायन्त जे केचो भयादतः गावो जग्निरे तस्मात् जाता अजावयः। तं यज्ञं बहिर्खि प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त सद्या रखयश्च मे। यत्पुरुखं व्यददुः कतिधा व्यकल्पयन् मुखं किमुस्यासीत् किं बाहु किमुरुपादा उच्येते। ब्राह्मणो स मुखमासीत् बाहुराजन्यः कृतः उरु तदस्य यद्वैश्य पदभ्यां गुं शूद्रो अजायत। चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत। श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। नाभ्या आसीदन्तरिक्षगुं शीष्णोर्द्योः समवर्तत। पदभ्यां भूमिर्दिश श्रोत्रा तथा लोकान् अकल्पयन्। यत्पुरुखेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं गृह्म इदं महाशरद्रवी। सप्तास्यासन्न परिधय श्री सप्तसमिदः कृताः देवा यदग्नं तन्वाना अबध्नं पुरुखं पशुम्। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्। तेहनाकं महिमानः सचन्त्र यत्र पूर्वे साध्याः सन्ति देवाः। ॐ अद्भ्यः संवृतः पृथिवेरशा च विश्वकर्मणः सवमर्तताग्रे। तस्य त्वष्टा विददद्रुपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे। वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमस परस्तात्। तमेव विदित्वाति मृत्यमेति नान्यः पन्था विद्यते यनाय। प्रजापतिश्चरति गर्भे अन्तर्जायमान बहुधा विजायते। तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हस्तस्सुर्भुवनानि विश्वा। जो देवेभ्यो आतपति जो देवानां पुरोहित। पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये। रुचं ब्राह्मं जनन्तो देवा अग्रे तदब्रुवन्। यस्तेव ब्राह्मणो विद्या तस्य देवा असन्नवशे। श्रीश्च ते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातम्। इखन्निखाणां महिखाणं सर्वलोकं महिखाणम्। इति अष्टाध्यायी रुद्रे द्वितीयोऽध्यायः।